अथ एकादशोऽध्यायः। हरिः ओम्। जुञ्जानः प्रथमं मनस्तत्त्वाय सविता धियः अग्निर्ज्योतिर्निचाज्य पृथिव्या अद्याभरत जुक्तेन मनसा भयं देवस्य सवितुः सवे स्वर्गाय शक्त्या जुक्त्वाय सविता देवान् स्वर्जतो धिया दिवम् बृहज्योतिः करिष्यतः सविता प्रसुवाति तन्न जुञ्जते मन उत जुञ्जते धियो विप्रस्य बृहतो विपश्चितः विहोत्रादधेवयुना विदेक इन्महि देवस्य सवितुः परष्टुतिः जुजेवां ब्रह्मपूर्व्यन्नमो बिर्विश्लोक एतुपथ्येव सूरेः शृण्वन्तु विश्वे अमृतस्य पुत्रा आये धामानि दिव्यानि तस्थुः यस्य प्रयाणमन्वन्य इद्युर्देवा देवस्य महिमा नमोजसा जः पार्थिवानि विममे स एतशोरजागुषि देवः सवितामहित्वनां देवसवितः प्रसुवजद्नं प्रसुवजद्नपतिं भगाय दिव्यो गन्धर्वः केतपुः केतन्नः पुनाद्वाचस्पतिर्वाचन्नः स्वदतु इमन्नो देवसवितर्जद्नं प्रणय देवाव्यग्गु सखिविदग्गु सत्राजितं धनजितग्गुस्वर्जितं रेचास्तोमग्गु समृद्धय गायत्रेण रथन्तरं बृहद्गायत्र वर्तनि स्वाहा देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् आददे गायत्रेण छन्दसाङ्गिरस्वत्पृथिव्याः सदस्थादग्निं पुरीख्यमङ्गिरस्वदा भर्त्रैष्टुभेन छन्दसाङ्गिरस्वद अभ्रिरसिनार्जसिद्वयाभयमग्निगु शके मखनितुग्गु सदस्थ आ जागतेन छन्दसाङ्गिरस्वद हस्त आधाय सविता बिभ्रद्भृग्गु हिरण्ययिम् अग्निर्ज्योतिर्निचाज्य पृथिव्या अद्याभरदानुष्टुभेन छन्दसाङ्गिरस्वद प्रतूर्तं भाजिन्नाद्रवरिष्ठामनुसंवतं दिवि ते जन्म परममन्तरिक्षे तव नाभिः पृथिव्यामधियो निरित जुञ्जाथाग्गुरासभञ्जुवमस्मिन्यामे बृहन्वसु अग्निं वरन्तमस्मयुम् जोगे योगे तवस्तरं वाजे वाजे हवामहे सखाय इन्द्रमूतये प्रतुर्वन्निज्जवक्रामन्न शस्तिरुद्रस्य गाणपत्यमयो भूरेहि उर्वन्तरिक्षं वीहि स्वस्तिगव्यूतिरभयानि कृण्वन् पूष्णा सयुजासः पृथिव्याः सदस्थादग्निं पुरीख्यमङ्गिरस्वदा वराग्निं पुरीख्यमङ्गिरस्वदच्छेमोऽग्निं पुरीख्यमङ्गिरस्वद्भरिख्यामः अन्वग्निरुखसामग्रमख्यदन्वहानि प्रथमो जातवेदाः अनुसूर्यस्य पुत्रा च रश्मीननुद्यावा पृथिवी आततन्थ आगत्य वज्रध्वानग्गु सर्वामृदो विधूनुते अग्निग्गु सदस्थे महति चक्षुखानि चिकीखदे आक्रम्य वाजिन् पृथिवीमग्निमिच्छरुचात्वम् भूम्यावृत्वायनुब्रूहि जतः खनेमतं वयम् द्यौस्ते पृष्ठं पृथिवी सदस्तमात्मान्तरिक्षग्गु समुद्रो जोनिः विख्याय चक्षुखात्वमभितिष्ठपृतन्यतः उत्क्राम महते सौभगायास्मादास्थानाद्रविणोदावाजिन्न वयग्स्याम सुमतौ पृथिव्या अग्निं खनन्त उपस्थे अस्याः उदक्रमिद्रविणोदावाज्र्वाकः सुलोकग्गु सुकृतं पृथिव्याम् ततः खनेम सुप्रतीकमग्निग्स्वोरुहाण अधिनाकमुत्तमम्
आत्वा जिघर्मि मनसा घृतेन प्रतीक्षीयन्तं भुवनानि विश्वा पृथुन्तिरश्चाव्ययसा बृहन्तं व्यतिष्ठमन्नैरभसन्दृशानम् आविश्वतः प्रत्यञ्चञ्जिघर्म्य रक्षसा मनसा तज्जुखेद मर्जश्रीस्पृहयद्वर्णो अग्निर्नाभिमृशे तन्वाजर्भुराणः परिवाजपतिः कविरग्निरेहव्यान्यक्रमीत ददद्रत्नानि दाशुखे परित्वाग्ने पुरं वयं विप्रगुसहस्य धीमहि दृहद्वर्णं दिवे दिवे हन्तारं भङ्गुरावताम् त्वमग्नेद्युभिस्त्वमाशु शुक्षणिस्त्वमद्भ्यस्त्वमश्मनस्परि त्वं वनेभ्यस्त्वमोखदिभ्यस्त्वन्नृणान्नृपते जायसे शुचिः देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् पृथिव्याः सदस्तादग्निं पुरीख्यमङ्गिरस्वत्खनामि ज्योतिष्मन्तं त्वाग्ने सुप्रतीकमजसरेण भानुनादिद्यतम् शिवं प्रजाभ्यो हि गुसन्तं पृथिव्याः सदस्तादग्निं पुरीख्यमङ्गिरस्वत्खनामः अपां पृष्ठमसि जो निरग्नेः समुद्रमभितः पिन्वमानम् वर्धमानो महाउमा च पुक्करे दिवो मात्रया वरिम्णा प्रथस्व शर्मजस्थो वर्मजस्थोच्छिद्रे बहुले उभे व्यचस्वती संवसाथामृतमग्निं पुरीख्यम् संवसाथागुस्वर्विदा समीची उरसात्मनः अग्निमन्तर्भरिख्यन्ति ज्योतिष्मन्तमजसरमित पुरीख्योऽसि विश्वभरा अथर्वत्वा प्रथमो निरमन्थदग्ने त्वामग्ने पुक्करादद्यथर्वा निरमन्थद मूर्ध्नो विश्वस्य भागतः तमुत्वा दद्यङ्गृहिः पुत्र ईदे अथर्वणः वृत्रहणं पुरन्दरम् तमुत्वा पाथ्यो वृखा समीधे दस्युहन्तमम् धनञ्जयगूरणे रणे सीदहोतः स्व उलोके चिकित्वान् सादया जज्ञगुसुकरेतसि यजो नौ देवावीर्देवान् हविखा जजास्यग्ने बृहद्यजमानेभ्ययोधाः निहोता होत्रे खदने वेदानस्त्वे दीदिवां असदत्सु दक्षाः आदब्धव्रतप्रमदर्भसिष्ठाः सहसरम्बरः शुचिजिह्वो अग्निः सग्गुसीदस्वमहां असिषोच स्वदेववीतमः विधूममग्ने अरुखं मियेद्य सृजप्रशस्तदर्शतम् अपो देवी रूपसृजमधुमतीरयक्ष्माय प्रजाभ्यः तासामास्थानाज्जिहतामोखदयः सुपिप्पलाः सन्देवायुर्मातर्ष्वा दधातु तानाय हृदयं जद्विकस्तम् जो देवानां चरसि प्राणथेन कस्मै देवभखडस्तु तुभ्यम् सुजातो ज्योतिखासः शर्मभरूथमासदत्स्वः वासो अग्ने विश्वरूपगुसंव्ययस्वविभावसो उदुतिष्ठस्वध्वरावानो दिव्या धिया दृशे च भासा बृहता सुशुक्वानिराग्ने जाहि सुषस्तिभिः ऊर्ध्व ऊखुण ऊतये तिष्ठा देवो न सविदा ऊर्ध्वो वाजस्य सनिता जदञ्जिभिर्भगद्भिर्भयामहे स जातो गर्भो असिरोदस्योरग्ने चारुर्बिभ्रेत ओखदीखु चित्राः शिशुः परितमगुस्यक्तून् प्रमातृभ्यो अधिकनिकृद्गाः स्थिरो भव वीड्वङ्ग आशुर्भव वाज्यर्भन्न प्रेतुर्भव सुखदस्त्वमग्नेः पुरीखवाहनः शिवो भव प्रजाभ्यो मानुषीभ्यस्त्वमङ्गिरः
माद्या वा पृथिवी अभिशोचिर्मान्तरिक्षम् वनस्पतीनां प्रैदुवाजीकनिक्रदन्नानद्रासभः पत्वा वनन्नग्निं पुरीख्यम् आपाद्यायुखः पुरा वृखाग्निं वृखणं वरन्नपाङ्गर्भगु समुद्रियम् अग्न आयाहिवीतये रेतग्गु सत्यमग्निं पुरीख्यमङ्गिरस्वद्भरामः ओखदयः प्रतिमोदध्वमग्निमेतग्गु शिवमायन्तमभ्यत्र जुक्माः व्यस्यन् विश्वा अनिरा अमीवानिखीदन्नो अपदुर्मतिञ्जहि ओखदयः प्रतिगृह्णीत पुक्पवतीः सुपिप्पलाः अयं भो गर्भऋत्वियः प्रत्नग्गु सदस्थमा सदद विपाजसा पृथुनाशो शुचानो बाधस्वद्विखो रक्षसो अमीवाः सुशर्मणो बृहतः शर्मणि स्यामग्नेरहग्गु सुहवस्य प्रणीतौ आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उषधीरिव मातरः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथ आपो जनयथा च नः मित्रः सग्गुसृज्य पृथिवीं भूमिं च ज्योतिखासः सुजातञ्जातवेदसमयक्ष्मायत्वा सग्गुसृजामि प्रजाभ्यः रुद्राः सग्गुसृज्य पृथिवीं बृहज्योतिः समीधिरे ते खाम्भानुरजसर इच्छुक्रो देवे खुरोचते सग्गुदृष्टां वसुभिरुद्रैर्धीरैः कर्मण्यामृदं हस्ताभ्यां मृद्वीं कृत्वा सिनीवाली कृणोतु ताम् सिनीवाली सुखप्रदा सुकुरीरास्वौपशा सा तुभ्यमदिते मज्जोखां दधातु हस्तयोः उखां कृणोतु शक्त्या बाहुभ्यामदितिर्धिया माता पुत्रं जथोपस्थे साग्निं बिभर्तु गर्भ आ मखस्य शिरोसि वसवस्त्वा क्रण्वन्तु गायत्रेण छन्दसाङ्गिरसवध्रुवासि पृथिव्यसि धारया मयि प्रजाग्गुराय स्पोखङ्गौ पत्यग्गु सुवीर्जग्गु सजातान्यजमानाय रुद्रास्त्वा क्रण्वन्तु त्रैष्टुभेन छन्दसाङ्गिरसवध्रुवास्यन्तरिक्षमसि धारया मयि प्रजाग्गुराय स्पोखङ्गौ पत्यग्गु सुवीर्जग्गु सजातान्यजमानाय इत्यास्त्वा क्रण्वन्तु जागतेन छन्दसाङ्गिरसवध्रुवासि द्यौरसि धारया मयि प्रजाग्गुराय स्पोखङ्गौ पत्यग्गु सुवीर्जग्गु सजातान्यजमाना यविश्वेत्वा देवा वैश्वानराः क्रण्वन्त्वानुष्टुभेन छन्दसाङ्गिरसवध्रुवासि दिशोऽसि धारया मयि प्रजाग्गुराय स्पोखङ्गौ पत्यग्गु सुवीर्जग्गु सजातान्यजमानाय आदित्यैरास्नास्य दितिष्ठे बिलङ्गृह्णातु कृत्वा यसामहीमुखामृन्महीञ्जोनिमग्नये पुत्रेभ्यः प्रायच्छददितिः श्रपयानीति वसवस्त्वा धूपयन्तु गायत्रेण छन्दसाङ्गिरस्वद्रुद्रास्त्वा धूपयन्तु त्रैष्टुभे न छन्दसाङ्गिरस्वदादित्यास्त्वा धूपयन्तु जागते न छन्दसाङ्गिरस्वद्विश्वेत्वा देवा वैश्वानरा धूपयन्त्वानुष्टुभेन छन्दसाङ्गिरस्वदिन्द्रस्त्वा धूपयतु वरुणस्त्वा धूपयतु विष्णुस्त्वा धूपयतु आदितिष्ट्वा देवी विश्वदिव्यावती पृथिव्याः सदस्थे अङ्गिरस्वत्खनत्ववटदेवानन्त्वा पत्नीर्देवीर्विश्वदिव्यावतीः पृथिव्याः सदस्थे अङ्गिरस्वद्दधतूघे दिखणास्त्वा देवीर्विश्वदिव्यावतीः
पृथिव्याः सदस्थे अंगिरस्वदभिन्ददा मुखे वरुत्रिष्ट्वा देवीर्विश्वदेव्यावतीः पृथिव्याः सदस्थे अंगिरस्वच्छ्रपयन्तु खेघ्नास्त्वा देवीर्विश्वदेव्यावतीः पृथिव्याः सदस्थे अंगिरस्वत्पचन्तु खे जनयस्त्वाच्छिन्नपत्रा देवीर्विश्वदेव्यावतीः पृथिव्याः सदस्थे अंगिरस्वत्पचन्तु खे मित्रस्य च रेखणी धृतो वो देवस्य सानसि द्युम्नं चित्रश्रवस्तमम् देवस्त्वा सवितोद्वपतु सुपाणिः स्वङ्गुरिः सुबाहुरुतशक्त्याम् अव्यधमाना पृथिव्यामाशादिश आपृण उत्थाय बृहती भवोदुतिष्ठध्रुवा त्वम् मित्रैतान्त उखां परिददाम्यभित्या एखामाभेदी वसवस्त्वाच्छ्रेन्दन्तु गायत्रीडच्छन्दसाङ्गिरस्वद्रुद्रास्त्वाच्छ्रेन्दन्तु त्रैष्टुभे नच्छन्दसाङ्गिरस्वदादित्यास्त्वाच्छ्रेन्दन्तु जागते नच्छन्दसाङ्गिरस्वद्विश्वे त्वा देवा वैश्वानरा अच्छ्रेन्दन्त्वा नुष्टुभे नच्छन्दसाङ्गिरस्वत आकूतिमग्निं प्रयुजग्स्वाहा मनो मेधामग्निं प्रयुजग्स्वाहा चित्तं विद्नातमग्निं प्रयुजग्स्वाहा वाचो विद्रेतिमग्निं प्रयुजग्स्वाहा प्रजापतये मनवे स्वाहाग्नये वैश्वानराय स्वाहा विश्वो देवस्य नेतुर्मर्तो भूरिदसख्यम् विश्वोराय इखुध्यति द्युम्नं वृणीत पुख्यसे स्वाहा मासु भित्था मासुरिखुम्बदृष्टुवीरयस्वसु अग्निश्चेदङ्करिख्यथः दृग्गुहस्वदेवी पृथिवी स्वस्तय आसुरी माया स्वधया कृतासि जुष्टं देवेभ्य इदमस्तु हव्यमरिष्टात्वमुदिः जज्ञे अस्मिन् द्रवन्नः सर्पिरासुतिः प्रत्नोः तावरेण्यः सहसस्पुत्रो अद्भुतः पर्स्या अधिसंवतो वरां अभ्यातर जतराहमस्मितां अव परमस्याः परावतो रोहिदश्व इहा गहि पुरीख्यः पुरप्रियोऽग्ने त्वन्तरामृधः जदग्ने कानि कानिचिदाते दारूणि दध्मसि सर्वं तदस्तु ते घृतं तज्जुहस्वजविष्ठ्य जदत्युपजिह्विका जद्वम्रो अतिसर्पति सर्वं तदस्तु ते घृतं तज्जुहस्वजविष्ठ्य अहरहरप्रयावं वरन्तोष्वायेव तिष्ठते घासमस्मै रायस्पोखेण समिखामदन्तोऽग्ने माते प्रतिवेशारिखाम नाभा पृथिव्याः समिधाने अग्नौ रायस्पोखाय बृहते हवामहे इरं मदं बृहदुक्थं जजत्रञ्जेतारमग्निं प्रेतना सुसासहिम् जाहासेना अभित्वरीराव्यादिनीरुगणा उत जेस्तेना जे च तस्करास्तंस्ते अग्नेऽपि दधाम्यास्ये दग्गुष्ट्राभ्यां मलिं लुञ्जम्भ्यैस्तस्करां उत हनुभ्यागुस्तेनान् भगवस्तांस्त्वं खादसुखादितान्न जे जने खुमलिं लवस्तेनासस्तस्करावने जे कक्षे ख्वगायवस्तांस्ते दधामि जम्भयोः जो अस्मभ्यमरातीयाद्यश्च नोद्वेखते जनः निन्दाद्यो अस्मान् दिप्साच्च सर्वन्तम् अस्मसा कुरु सग्गूषितं मे ब्रह्म सग्गूषितं वीर्यं बलम् सग्गूषितं क्षत्रं जिष्णुजस्याहमस्मि पुरोहितः उदेखं बाहु अतिरमुद्वर्चो अधो बलम् क्षीणोमि ब्रह्मणा मित्रानुन्नयामि स्वां अहम् अन्नपतेन्नस्य नो देज्जनमीवस्य सूक्ष्मिणः
प्रप्रदातारन्तारिख ऊर्जन्नो देहि द्विपदे चतुष्पदे हरिः ॐ दृशानो रुक्मः।